श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। श्रीलक्ष्मीनृसिंहपञ्चाशत्। नृसिंहसूरिमाचार्यं नृसिंहं परदैवतं प्राप्य प्रापकभावेन प्रपद्ये परवानहं। नृसिंहसूरिमाचार्यं नृसिंहं परदैवतं प्राप्य प्रापकभावेन प्रपद्ये परवानहं। भक्तत्राणपरायणत्वमतुलं भक्तेषु सन्दर्शयन् स्तूणाभेदनकर्मणापि घटयन् दिव्यां दयामर्भके व्याप्तिञ्च स्वयमेव साधु निबहे सर्वत्र सन्नादयन् देवश्रीनिर्हरिः मदीयहृदये जेजीयतां सन्ततं। भक्तत्राणपरायणत्वमतुलं भक्तेषु सन्दर्शयन् स्तूणाभेदनकर्मणापि घटयन् दिव्यां दयामर्भके व्याप्तिञ्च स्वयमेव साधु निबहे सर्वत्र सन्नादयन् देवश्रीनिर्हरि मदीयहृदये जेजीयतां सन्ततं। वेदानामपि गोचरो न भगवान् वेदैर्हि वेद्यो हरिः भेदेनासुरवेश्मनि प्रमुदितः स्तम्भस्य साक्षात् अभूत् दृष्ट्वा तृप्तिमवापु अद्भुतवपुं कोपेन सौम्यं क्षणात् प्राप्तुं तं प्रयतस्व मानसमम प्रीत्या समीच्या सदा प्रह्लादपरभक्तियोगमहितः प्रह्लादयन् मानसं सर्वेषुत्तमतामवाप्य नृहरिं साक्षाच्च कुर्वन् स्वयं पूर्णः सन् परमं प्रपद्यतरधरणा वानन्दमद्युज्ज्वलम्। त्वं चास्वाश्रयतादृशं नरहरिं हे मानसाद्यस्थिरं साधूनां परिरक्षणाय दुरितध्वंसाय सद्धर्मिणां धर्मस्य स्थितये च जन्म लभते यद्यद्यदापेक्षितं सत्यं ज्ञानमनन्तमुज्ज्वलतरानन्दं सदा निर्मलं तद्ब्रह्म स्वयमुद्बभूव जगतां क्षेमाय सिंहाननं भृत्यं रक्षितुमुद्यतो बहुविधां रीतिं वरस्य स्मरन् दिव्यं चापि सुदर्शनं पिहितवान् ब्रह्मोति सम्माननः भक्तं भृत्यमनन्तशोभनगुणा रामं किशोरं परं गाढाश्लेषविधानसौभगमिदं सौदर्शनं ते वपुः प्रह्लादावनसंभृतेन वपुषा दिव्येन सेवां दिशन् श्रीलक्ष्मीनरकेसरी वितनुतात् श्रेयांसि भूयांसि मे येन व्याप्तमिदं समस्तभुवनं यः सन्निधत्ते सदा तस्मादन्यमहो श्रयेय शरणं कवा कथं वा मनः। वैकुण्ठे बहुशोभने मणिमयैस्तम्भैः सहस्रैर्युते सच्वोन्मेषसमिध्यमानसुभगे पर्यङ्कवर्ये सदा राजद्भास्करकोटितुल्यरुचिना सकाशमानप्रभुः दुष्टे तामसदानवस्य सदने जातो हि मां रक्षितुं स्तम्भः किन्नु चकार भव्यसुकृतं यच्चेतना वाञ्छितः तिष्ठन्नेव समस्तलोकशरणं योऽसूतसिंहाननं नायं दारुमयो न चोपलमयः स्तम्भो न वा मृण्मयः
नूनं श्रीनृसिंहजन्मनिलयो वैदूर्यवर्यात्मकः जातस्तम्भवरं बभञ्जनृहरिः चिच्छेदवक्षस्थलं भक्तत्राणकृतक्षणस्य निखिलं क्रूरद्विधं चेष्टितम् उत्सङ्गे पितरं निधाय हृदयं निर्भिद्य पुत्रं परं शान्तेन स्वयमालिलिङ्गसुभगं वक्षस्थलेनाद्भुतं प्रह्लादेन रतां निरीक्ष्य नरतां तत्याजनैव स्वयं तत्ता ते मृगतामुदीक्ष्य मृगताम् अङ्गीचकारानने रूपव्याकरणं समस्तजगतां यत्कृत्यमाहुर्बुधाः तद्रूपं न दृगस्य नैव मनुजस्येत्यद्भुतं दृश्यते नास्तीत्याह पिता तदस्ति भुवने सर्वत्र पुत्रो वदत् स्याच्चेदृष्टिपथं न याति भगवान् प्रपच्चकस्मादिति एतावद्विरते हिरण्यकशिपौ नैव प्रभुः सम्भवेत् पुत्रं हन्तुमतोऽद्यतो धनुसुतः तस्माद्दिजज्ञे हरिः सर्वव्याप्तिं मुशन्ति दैवतवरे नारायणे पण्डिताः सर्वान्तर्यमनेन तादृशमिति प्राज्ञा हि निश्चिन्वते स्थाणौ ज्ञानयुते तथैव हि जटे द्रव्ये च सत्तां हरेः व्यक्तिं दर्शयति स्म साधुतनवै तस्मै नमस्या इमाः कोपः कञ्चन धिक्कराति करुणा चोरीकरोतीतरां नेत्रं तामसरक्तमांसलमतो दिव्यारविन्दोज्ज्वलं हस्तौ पाटनसङ्गिनौ पटुतरा वाश्लेष सुव्यापृतौ ताते तत्तनये विहारसरणिः दिव्यानुसिंहस्य नः पुत्रं नाशयितुं यदा प्रववृत्ते सन्तं स्वकं दैत्यराट् दूतं तं निजगान दैवतवरः श्रीमान् नृसिंहो हरिः भेतव्यं न कदापि साधुभिरिदं विश्वस्य तच्छासनं स्थातव्यं परभक्तियोगभरितैः क्षेमाय योगाय च दिव्यजन्म तथैव कर्म मनुजा जानीत यूयं ममेत्याह श्रीयदु पुङ्गवः करुणया तत्सत्यमीक्षामहे स्तूणातः कथमुद्भवद्दिति सुतध्वंसः कथं वा धृतं सौम्यक्रौर्यसमन्वयः कथमिवैकस्मिन् क्षणे जायतां स्तम्भं स्वेन विनिर्मितं मणिमयं निश्चित्य तेनोजितं गर्वात्यर्वं पितामहादिविनुतं गूढं न वेत्तुं क्षमः दिक्कुर्वन्तनयं च भीषणवचो गुम्भैर्बलादर्दयन् दुर्दर्शं हि ददर्श दिव्यपुरुषं यादृच्छिकं दैवतं किन्ते सद्महरे हिरण्यकशिपोः स्तम्भो न जानासि किं भग्न किं न पुनः सुरारिरपि त्याज स्वयं जीवितं तस्मात् पुण्यतमे वसामि सदने तस्यैव किं नोचितं प्रह्लादः परमाप्रयो हि वसति श्रेष्ठं ततः किं गृहं विश्वं रक्षितुमुद्यतेन विधिना दत्ते वरे दानवः विश्वं सच्वविवर्जितं विहितवान् धर्मं जगान स्वयं धर्मो भागवतापराधनिचयो रूपं नृसिंहात्मना धृत्वा तं निजगान भूरि यशसे धर्माय तस्मै नमः दूरीकर्तुमना हिरण्यकशिपुं दूरीचकार श्रियं सात्वज्ञातविनिग्रहा सकरुणा गुप्त्यै कदाचित् भवेत् तन्नाम्येव हिरण्यमस्त्यभिमतिस्तस्या अपि स्यादिति नूनं योगनृसिंहरूपमभजत्
वन्देद्भुतं दैवतं वृत्तिं कल्पितवान् क्षणेन जगतां धर्मस्य चोन्मूलकं हत्वा त्वं नृहरेण नभश्चरणगान् भूयोऽपि सुस्तान् व्यदाः स्वं स्वं भागमवाप्य शोभनधियो भूयस्तरां केचराः निर्भीका सुखमाप्नुवन् मम विभो शान्तिं विदत्स्वादरात् वेदा निर्वृतिमापभागतमनो भूतिं परां योगिनः सिद्धिं सत्तपसां प्रसूतिमभजन् पुष्टिं तपस्यादनाः सर्वे किं पुरुषा महापुरुषतां विद्याश विद्याधराः गन्धर्वाशुभगाननैपुणमहो किं किं न साध्यं हरे को पश्यन्ति मयोरवश्रुतिमयो देहोऽनुकम्पामयः वीक्षा धर्ममयी मनःप्रियमयं श्रोत्रे विवित्सामये श्वासास्तोषमया करौ सुममयौ जिह्वासुधामय्यपि ज्ञानानन्दमयं भजामि हरिं रक्षामयं दैवतम् येन त्वं सुरवैरिणं निहतवान् शिश्लेषणेयार्भगम्बकं येनैवाभयमाश्रितेषु निददे दत्रे च येनाचलः पद्मं येन धृतं धृता च हरिणी पद्मासुभूत्यै सतां सोऽयं रक्षणदीक्षितस्तव करो मां रक्षदादन्वहं दुःखं दुर्धरमन्व भाविशिशुना भूयस्तरां दुर्वचं तत्रोदासि कुतत्वदीयनिधने किं नानुतापस्तव स्वीयेनैव बलेन दानवसुतः संरक्षितश्चेत्त्वयं कां शक्तिं परभक्तिरूपमहितां श्रद्धत्महे कथ्यतां सिंहस्त्वं गिरिकन्दरेषु वसति सम्प्राप्य सम्मोदसे स्तम्भे तामससद्मणिस्थिरतरं स्थातुं कथं प्राभवः स्तम्भं तं तरसा प्रपीड्य धनुजप्राणांश्च कोलाहलात् मोदं साधुजने तनोषि भगवन् संरक्ष माम् अर्भकं सिंहासन्दिवने गिरौ च गहने तुङ्गे स्वतन्वा मृगाः गुल्मे शैलपदे जनिस्तु विदिता तेषां निसर्गोचिता जातस्त्वं नरकेसरी मणिमय स्तम्भाद्गृहे रे प्रभो सर्वेष्वेव ततोचलेषु ददृशे नारायणः केसरी वैकुण्ठे प्रलये च नीरभरिते क्षीरो बुधौ वासतां स्वान्ते पर्वतमूर्धसु श्रुतिगिरां चूडापते पदे भूतले सन्ध्यायां शरणागतार्तिदलने प्रह्लादनामोद्धृतौ भक्तानां परितो विभासि भगवन् श्रीमन्नृसिंहप्रभो एकं त्वं व्यहनो हिरण्यकशिपुं प्रह्लादहिंसोल्बणं सङ्ख्यातुं च न पारयेर्मम कृते जानीहि न त्वं क्षमः तावन्तीह वसन्ति पुष्कलतया पापान्यसङ्ख्यानि मे प्राज्ञानां परिभावकानि भवतो भीषाकराण्यप्यहो दृष्टं नैव च विश्रुतं भगवतस्ते रूपम् अत्यद्भुतं जायाते निजगादनैव निकटे याति स्म या भीतितः तद्भव्यं वपुरातनोतु जगतां भद्राणि नित्यार्निनो ब्रह्मेशानमुखैर्यदेव बहुधा संसेवितं शाश्वतं पश्येमाद्भुतरूपमञ्जलिभरा जीवेम भूयस्तरां नन्दामाद्भुतचेष्टितेन नृहरेर्मोदाम दिव्यासमाः दासास्तस्य भवाम साधु शृण्वामानन्दवृत्तादिकं
प्रब्रूमः शरदः शतं भगवतो जीता वयं स्याम च दिव्यायाद्भुतकर्मणे दितिमुतध्वंसोद्यतायानिशं भव्याय प्रियकारिणे भगवते शान्तोदितायात्मने वैकुण्ठाय नृसिंहरूपवहनायानन्द सन्दायिने प्रह्लादप्रियसम्भवाय महसे तुभ्यं नमस्यायिमाः स्तोत्रं तु किं यते मया चपलतः किं तेन दुष्टोऽस्म्यहं तुष्टश्चेत कथमपि अनन्तविभवो धन्यो भवेयं ध्रुवं ज्ञानं सङ्कुचितं ममेति विदितं क्षोधक्षमं नेति चेत् हन्ताहं परितोषमेमि भगवन् काचिन्न हानिर्मम बाह्याडम्बरलोकनेन बहवो भ्राम्यन्ति विज्ञानिनः बाह्याडम्बरमप्यनन्दमहिम त्वं स्वीकरोषि ध्रुवं तेनैवासुरनायकोऽपि निधनं सम्प्रापितस्तत्क्षणात् हित्वाडम्बरजालमाशुन्हरे वात्सल्यतो रक्ष मां क्वाहं मन्दमति नृसिंहविभवः क्वेतीव चिन्ता न मे भीत्या चैव लिखामि नैव परितो वाचा स्पृशामीश्वरं दूर्तत्वं मम जागरूकमनिशं स्यान्मूर्खता बालता रत्ने भयोऽपि यथादरो भवति तत् पेट्यां तथामस्तु तौ अस्माकं तु सुदर्शनं दितिसुतस्यादर्शनं तत्त्वतः प्रह्लादेन विशिष्टता नरहरेरेदत्ति संविद्यते प्रायस्ते पुरतः सुदर्शनमयं रूपं ततो दृश्यते तावत् कं महदुल्बणं कथमिव प्राप्यं व्रताङ्गेन ते किं ब्रूयां तव वैभवं नरहरे कां वा सपर्यां हितां कर्तुं सम्प्रति सर्वदेव सुभगां त्वत्तोषिणीं सन्मतां सर्वत्र त्वमसीति रूपितमिदं तत्त्वं यदि स्वीकुरु प्रायप्रेष्ठतमं तथान्यदपि वा प्रीत्या कृतार्थं कुरु वेदात्मनृहरे विभासि कथमं रूपं प्रपद्य श्रुतौ किं रूपं नमकस्य जातु चमकस्येत्येव सशीयते नेति प्रत्ययवान् हिरण्यकशिपुः भावेतरं भावयन्नास्ति प्रत्ययगोचरश्च चमकं त्वामाश्रये भूतये स्तम्भो भिद्यत दानवस्य हृदयं तीक्ष्णैनकैरञ्जसा ब्रह्माद्वैतविदां विचारसरणिः तूर्णं तु चूर्णीकृता ध्वस्ताहं मतिराशुपामरजने नादेन निर्यापितः गर्भस्तेन विभेदयाद्यन्हरे मत्पापराशिं क्षणात् माता त्वं नृहरि न चैव विदितो भेदः पुमान् स्त्रीति वा वक्षो भेदनकर्मणा दृढतया जाने पुमांसं परं साक्षीं ताकिङ्कसे केसरी मम गुरुः त्वामाह सिंहीं परां न स्त्री नैव पुमानिति प्रतयुतुं स्याचेष्टितं तेऽद्भुतं माता त्वं न हि मे यतामुपगतः स्मृत्या हि मेयं जगुः स्तूणामानमभूत्मितो हि भगवन् स्तम्भैर्गदेशे ध्रुवं मातृत्वं व्यवृणो निजार्भककृते वात्सल्यसन्दुक्षितः तत्ता तस्य तु मापको भवसि चेत् क्लिष्टं समस्तं प्रभो प्राज्ञस्त्वां परिचिन्वते नरहरिं वैकुण्ठकण्ठीरवं मन्ये तेन रतां कदाचिदपि ते नेच्छन्त्यकस्मादपि वैकुण्ठो हरिरेव तस्य निलयो लोकोतदेशोऽपि वा वैकुण्ठीय हरिर्भवेदपि कथं ज्ञातुं प्रगल्भा वयं
स्तम्भादुद्भव आशुनाशनमरेर्बालस्य संलालनं योगपङ्कजया विशिष्टहसनं जगदिभिर्दर्शनं सद्मन्यध्वनिमानसे सुमनसां सद्वर्तनं सर्वदा स्मर्तॄणां परमाद्भुतं च निखिलं वृत्तं नृसिंहं प्रभो सन्ध्यां त्वां परिचिन्वते सुकृतिनः सन्ध्योदितं दैवतं सन्धानं जगतां नृसिंहवपुषा सम्यक् त्वया सूचितं सन्ध्या त्वं समभूर्हिरण्यकशिपोः सायन्तत्नि तत्सुते प्राचीमद्विषये विभासि भगवन् माध्यन्दिनीति ध्रुवं सिंहत्वं नरतो भयं त्वयि वयं प्रेक्षामहे भाग्यतः कान्तारे नरगन्धमात्ररहिते शैले गुहाभिर्युते स्वैरं सञ्चरणं तव प्रियतमं जानामि सिंहोचितं किं तेन स्वदतेन रत्वसुभगं मच्चित्तसंशीलनं दोषाणां निलयो हिरण्यकशिपुः दोषान् गुणानां निधौ दद्यौ स्वीयसुतेऽपि हन्त भवति वाद्यन्त किं स्रोभवत् दोषं तं परिकल्प्य कारणतया जातप्रदोषे स्वयं दुष्टं ध्वंसितवान् तयैव वृजिनध्वंसं विदत्स्वाद्य मे रामे रञ्जितमानसे रतिकरे दिव्यात्मना मन्वः साक्षान्मन्मथमन्मते रसमये कृष्णे च दृग्गोचरे रूपं ते परमं सटादिसहितं सैंहं सदा भीषकं कस्मात् वीक्षितुमुत्सुका प्रतिदिनं जानेन ते वैभवं सिंहस्त्वं न हि सेव्यसे वनचरैः सिंहैस्तथान्यैर्मृगैः त्वामत्यन्तविलक्षणं विसदृशं ज्ञात्वा द्रवन्त्येव ते सेवन्ते मुनयस्तथैव यतयो ज्ञात्वा परं पुरुषं तस्मादादरमातनोषि नृहरे सबविने साम्प्रतम् चिन्तातीतविभूतिकस्य भवतः तत्त्वं महान्तोऽजगुः चिन्त्य साधु विचित्ररूपगुणकर्माद्यै वरिष्ठैरपि निश्चिन्ता इह सञ्चरेम बहुधा संसेवमाना प्रभः त्वामद्यद्भुतमूर्तिभिर्नवनवाभिर्भ्राजमानं गिरौ प्रह्लादी परमान चास्ति भगवन् भक्तिस्त्वयि स्थेयसि प्राज्ञानामनुवर्तनं च न हि मे सम्पद्यतां किं नु मे देवी सा करुणा न चास्ति यदि ते का वा गतिः सम्भवेत् मामाराधवमन्दमप्यतितरां श्रीमन्सिंहार्भकम् स्तोतुं न प्रभवामि मन्ददीक्षणः जानामि चैतद्ध्रुवं नुन्न सार्थकतां करोमि वचसां द्वित्राक्षरां रेडनात् वाचा त्वं पीरतुष्यसीति विदितं मज्जल्पनं स्वीकुरु श्रेयस्सन्ततिमादरेण पठतां एतं स्तवं श्रीहरेः स्तोतुं न प्रभवामि मन्ददीक्षणः जानामि चैतद्ध्रुवं नुन्न सार्थकतां करोमि वचसां द्वित्राक्षरां रेडनात् वाचा त्वं पीरतुष्यसीति विदितं मज्जल्पनं स्वीकुरु श्रेयस्सन्ततिमादरेण पठतां एतं स्तवं श्रीहरेः आत्रेयकविवादिसिंहगुरुराट् सेवारतो भूतये भक्त्या श्रीनिधिराघवः सुमनसां सेवात्मिकाम् आतनोत् मालोलो मधुसूदनो मधुमयी माता तया भार्गवी मान्यो वेदशिरो गुरुश्च मुदिताः प्रीता भवन्द्वन्वहम् आत्रेयकविवादिसिंहगुरुराट् सेवारतो
भूतये भक्त्या श्रीनिधिराघवः सुमनसां सेवात्मिकाम् आतनोत् मालोलो मधुसूदनो मधुमयी माता तया भार्गवी मान्यो वेदशिरो गुरुश्च मुदिताः प्रीता भवन्द्वन्वहम् इति श्रीलक्ष्मीनृसिंहपञ्चाशत् सम्पूर्णं कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्तमहादेशिकाय नमः। अस्मद्गुरुभ्यो नमः।